ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तनपुंसकलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य सप्तमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् पाठे सर्वादौ वयं तत्र शीपा इति आकारान्तः शब्दः यः नपुंसकलिङ्गे भवति तद्विषये पठितवन्तः। तत्र विशेषेण आतोधातोः इत्यनेन सूत्रेण लोपः सम्भवेत् वा अथवा न इत्येतस्मिन् विषये सन्निपातपरिभाषां पुरस्कृत्य अस्माभिः तत्र विमर्शः कृतः। सर्वविधमपि विमर्शं स्थानिपदभावाख्यं सन्निपातपरिभाषापरकं च तत्र विधाय सर्वान्ते तत्र उक्तं यत् आतोधातोः इत्यत्र लक्षणप्रतिपदोक्तपरिभाषया प्रतिपदोक्तः एव आकारान्तः धातुः गृह्यते। इह तु पाधातोः ह्रस्वत्वे पुनर्दीर्घे सति अवगम्यमानं पास्वरूपं लाक्षणिकमेव इति न तस्य अत्र ग्रहणम् इति आस्तां तावत् इति व्याख्यातुः मतं पुरस्कृत्य अस्माभिः दृष्टम्। उद्ग्रन्थे अयं विचारः द्रष्टव्यः कदाचित् स्यात्। अस्तु, परन्तु युक्तिस्तु प्रबला अस्ति। तदनन्तरम् इकारान्ताः शब्दाः नपुंसकलिङ्गे अस्माभिः पठितुम् आरब्धाः। तत्र वारि इति शब्दस्य रूपाणां विषये अस्माभिः तत्र पठितुम् आरब्धं। तत्र तस्मिन् क्रमे सर्वादौ सूत्रम् अस्माभिः पठितं स्वमोर्नपुंसकात् इति। तत्र उक्तं यत् क्लीबात् अङ्गात् परयोः स्वमोः लुक् स्यात् इति अर्थः दृष्टः। वारि इति रूपं साधितं। प्रथमा एकवचनेपि द्वितीया एकवचनेपि इदं रूपं सिद्धं भवति। ततः सोः अमश्च लुकि रूपं भवति इति उक्तं तत्र व्याख्यायां। तदनन्तरं द्विवचनस्य बहुवचनस्य च रूपाणां साधनाय तत्र अग्रिमायां प्रक्रियायां नुमः अपेक्षा भवति। तत्र इकोज् विभक्तौ इति सूत्रम् अस्माभिः पठितं। तस्य सूत्रस्य अर्थः दृष्टः यत् इगन्तस्य क्लीबस्य नुमागमः स्यात् अचि विभक्तौ इति। ततः परं तत्र अस्माभिः वारिणी इति द्विवचने वारीणि इति बहुवचने इति इमानि रूपाणि साधितानि। इमानि रूपाणि अर्थात् रूपद्वयमिदं प्रथमाविभक्तौ अपि भवति, सम्बोधनप्रथमायामपि भवति, किञ्च द्वितीयायामपि भवति इदं रूपद्वयम्। अस्तु, ततः तत्र विशिष्टः कश्चन सिद्धान्तः पठितः। उक्तं तत्र मूले एव न लुमताङ्गस्य इति निषेधस्य अनित्यत्वपक्षे सम्बुद्धिनिमित्तो गुणः हेवारे हेवारि इति। नाम न लुमताङ्गस्य इति तत्र अनित्यतां भजते, नाम एकत्र प्रवर्तते अपरत्र न प्रवर्तते, अतः अनित्यत्वं पुरस्कृत्य एव अत्र अस्माकं पुरतः द्विविधं रूपं सम्बोधने लभ्यते इति तत्र अस्माभिः पठितम्। तदनन्तरं तत्र तृतीया विभक्तेः एकवचनस्य रूपम् अग्रे साधनीयं वर्तते, परन्तु ततः पूर्वम् अत्र अतीव महत्त्वपूर्णः विषयः एकः व्याख्यात्रा चर्च्यमानः वर्तते, यस्य च विषये किञ्चित् अस्माभिः गतपाठे आरब्धम्। अधुना अद्य च तस्मिन् विषये इतोपि अग्रे किञ्चित् पठनीयं वर्तते। सः कः विषयः अर्थात्
नलुमताङ्गस्य इति निषेधः अनित्यः इत्यत्र बीजं किं भवति, नाम किं प्रमाणं भवति, विनिगमकं किं भवति अथवा ज्ञापकं किं भवति, तद्विषये व्याख्यात्रा उक्तं यदुक्तं तद् अस्माभिः गतपाठस्य अन्ते पठितं। नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र उक्तम् अत्र च इकोच् विभक्तौ इति अज् ग्रहणं ज्ञापकं, नाम नलुमताङ्गस्य निषेधस्य अनित्यत्वं यद् मूले उक्तं तत्र ज्ञापकं व्याख्याता बोधयन्नस्ति आभिः पङ्क्तिभिः। अत्र च इकोच् विभक्तौ इत्यत्र अज् ग्रहणं ज्ञापकं भवति। ततः कथितं हलादिषु भ्यामादिषु सत्यपि नुमि नलोपः प्रातिपदिकान्तस्य इति तस्य लोपसम्भवादिति व्यर्थम् इति, अचि इति व्यर्थम् इति। नाम भ्यामादौ परतः नकारस्य नाम आगतस्य नुमः निवृत्तिः भवितुम् अर्हति। नलोपः प्रातिपदिकान्तस्य इति अस्ति एव, नुं न भवतु एतदर्थं खलु अचि उच्यते। अतः प्रयोजनं नास्ति। कुतः? यतोहि नुम् आगच्छतु, ततः परं तस्य लोपाय नलोपः प्रातिपदिकान्तस्य इति विधिः अस्ति एव खलु, इति सूत्रम् अस्ति एव किल। अतः अत्र अचि इति ग्रहणं न कर्तव्यं। तद् ग्रहणं तस्य न क्रियते यदि, तर्हि अपि अत्र कार्यं सिद्ध्यति। अतः अचि इति व्यर्थं, परन्तु व्यर्थं नास्ति। व्यर्थं सत् इदम् अचि अत्र ज्ञापयति यत् नलुमताङ्गस्य इति योऽयं तत्र निषेधः वर्तते, सः निषेधः अनित्यः वर्तते इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं सप्तमः पाठः तत्र अजन्तनपुंसकलिङ्गप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् अष्टमः पाठः अजन्तनपुंसकलिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र भवति आरब्धः। अस्मिन् ज्ञापके सत्येव, नाम अस्मिन् ज्ञापकप्रसङ्गे एव व्याख्याता अग्रे द्वित्रान् विचारान् इतोपि उपस्थापयन्नस्ति। तान् वयं यथामति शृणुमः, यथामति अवगन्तुं यत्नं च कुर्मः। तेषां विचाराणां कथयति न च सम्बुद्धिव्यावृत्त्यर्थम् अज्ग्रहणम्। एवं खलु, नाम पूर्वपक्षी कथयति अस्तु भ्यामादौ परतः तु भवतः नुमः निवृत्तिः क्रियते न लोपः प्रातिपदिकान्तस्य इत्युक्त्वा, परन्तु सम्बुद्धौ परतः नुमः निवृत्तिं कथं करिष्यति यदि अचि इति पदं नास्ति? तर्हि सम्बुद्धिसंज्ञकः सुप्रत्ययः यदा परतः भवति तदा वा नुमा भाव्यं खलु। अतः सम्बुद्धिपरतः नुमः प्रवृत्तिः न स्यात्, तदर्थम् अच् ग्रहणस्य तत्र चारितार्थ्यं वर्तते इति न वक्तव्यं भवता इति पूर्वपक्षिणः कृते उच्यमानं वर्तते। कथयति कुतः न वक्तव्यं, तत्र युक्तिः प्रदर्श्यते। कथयति तत्र नुमिसति नङि सम्बुद्ध्योः इति निषेधेन, नाम नुम् यदि स्यात् तर्हि तत्र नङि सम्बुद्ध्योः इति निषेधः प्रवर्तेत। तत्र नाम नुमः प्रसङ्गे सति अयं निषेधः अपि तत्र प्रवर्तेत। इदानीं तत्र योऽयं तत्र निषेधः वर्तते, तस्य विषये किञ्चित् अत्र अस्माभिः ज्ञातव्यं भवति। नाम तस्य अर्थः कः इति चेत् ङौ परतः सम्बुद्धौ च परतः नकारलोपः न भवति इत्युच्यते। ङौ परतः नाम सप्तमी विभक्तेः एकवचनं ङि इति यदा परतः भवति, सम्बुद्धौ च सम्बुद्धिः च यदा परतः भवति तदा नकारस्य लोपः न भवति। तत्र हे चर्मन्
हे वर्मन् इत्यादीनि रूपाणि साध्यन्ते। कथयति तत्र नुमि सति नञि सम्बुद्ध्योः इति निषेधे सति नकारश्रवणप्रसङ्गात् इति वाच्यं, नाम इति पूर्वपक्षी एव कथयन् अस्ति एतावता। तस्य कृते आरब्धं वर्तते आरम्भे एव, न च त्वया इत्थं वक्तव्यं, परन्तु सः तत्र प्रबलां युक्तिं, नाम स्वकीयां युक्तिं पुनरपि प्रबलां कुर्वन् अस्ति। सम्यक्। नाम नुमि सति नञि सम्बुद्ध्योः इति निषेधे सति, नाम तेन नुम् यदि आगतः तर्हि तस्य नुमः लोपः भवितुं नार्हति कथञ्चिदपि, यतोहि नञि सम्बुद्ध्योः इत्यनेन सम्बुद्धौ परतः नकारस्य यः लोपः न लोपः प्रातिपदिकान्तस्य इत्यनेन प्राप्यमाणः भवति, सः न भवति। सम्यक्। भ्यामादौ तु चिन्ता नास्ति, परन्तु सम्बुद्धौ परतः तु न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रवृत्तिरेव न भवति। एवं खलु। कथयति नकारश्रवणप्रसङ्गात्, तर्हि वारिन् वारिन् इति अनिष्टं रूपं स्यात् सम्बोधने। कथयति सम्बुद्धेः लुकालुप्तत्वात्, ततः पूर्वं किम् उक्तं, नकारश्रवणप्रसङ्गात् इति वाच्यम्, इति वाच्यम् इत्यस्य अन्वयः क्व, न च इत्यत्र। नाम न च एवं रीत्या भवता यद् उच्यमानं वर्तते तद्वाच्यं। कुतः न वाच्यं, तद् अधुना उच्यमानमस्ति। किं कथयति सम्बुद्धेर्लुकालुप्ततया, नाम सम्बुद्धिः या वर्तते अर्थात् सुप्रत्ययः, तस्य लुकालोपः भवति। एवं किल, तत्र एङ्घ्रस्वात् सम्बुद्धेः इत्यपि खलु इति प्रवर्तते किल तत्र। कथयति लुकालुप्ततया प्रत्ययलक्षणाभावेन नुमः प्राप्तेरेवाभावात्। आम्, अत्र इदानीम् एतदस्माभिः चिन्तनीयमस्ति। तत्र एङ्घ्रस्वात् सम्बुद्धेः इत्यनेन अस्माभिः लोपः विधेयः वा, अथवा तत्र इदं यद्वर्तते किं स्वमोर्नपुंसकात् इत्यनेन वा लोपः विधेयः। वस्तुतः लुक् विधेयः यदि, तर्हि एङ्घ्रस्वात् सम्बुद्धेः इत्यनेन लुक् न भवति, तेन लोपः भवति। लुक् लोपयोः यद्यपि अर्थः समानः, अदर्शनमेव भवति, परन्तु लुक् लुप् श्लु एते ये लुमन्तः वर्तन्ते, एतेषां प्रयोजनं किञ्चन वर्तते। अतः प्रकृते तत्र स्वमोर्नपुंसकात् इत्यस्य अपि सर्वाणि निमित्तानि सन्ति एव सम्बुद्धौ परतः सत्यपि। अतः एङ्घ्रस्वात् सम्बुद्धेः इत्येतत्, यतः वारि इति ह्रस्वान्तं वर्तते किल, वारि इति ह्रस्वान्तत्वं यदि वर्तते, तर्हि तत्र एङ्घ्रस्वात् सम्बुद्धेः इत्यस्य प्रवृत्तिः स्यात् परतः सु इत्यस्य लोपार्थम्। एवं खलु। तथापि परत्वात् अत्र स्वमोर्नपुंसकात् इत्यस्य प्रवृत्तिः ज्ञेया, अतः एव लुक् भविष्यति खलु। अन्यथा लुक् एङ्घ्रस्वात् सम्बुद्धेः इत्यनेन न विधीयते, तेन लोपः विधीयते, एतेन लुक् विधीयते इति अस्माभिः अत्र बुद्धौ स्थापनीयं भवेत्। कथयति अग्रे तदेव, नाम तत्र नुमि सति, नाम समाधानं, नाम कुतः त्वया इदं न वाच्यम् इति पुनः पश्यन्तु। सम्बुद्धेर्लुकालुप्ततया, सम्बुद्धिः स्वमोर्नपुंसकात् इत्यनेन लुकं प्राप्नोति प्रत्ययलक्षणाभावेन, नलुमताङ्गस्य इति खलु प्रवर्तते तत्र नुमः प्राप्तेरेवाभावात्, नाम तत्र नुम् इति न प्राप्नोति एव, नाम तत्र नुम् केन कर्तव्यः, इकोचि विभक्तौ इत्यनेन कर्तव्यः खलु। विभक्तिपरकत्वम् अपेक्षितं, विभक्तिपरकत्वम् एव नास्ति यदि, तर्हि नुम् कथं स्यात् इति। विभक्तिपरकत्वं नाम तदेव प्रत्ययलक्षणस्य तत्र निषेधः खलु उच्यते, नलुमताङ्गस्य इति तत्र प्रवर्तेत इति। अग्रे कथयति
नलुमता इति निषेधस्य नाम नलुमताङ्गस्य इति निषेधस्य अनित्यत्वे तु नाम अनित्यत्वं यदा अस्माभिः स्वीक्रियते तदा तु सम्बुद्धौ प्रत्ययलक्षणेन प्राप्तं नुमं नाम अयम् अनित्यः खलु नलुमताङ्गस्य तर्हि प्रत्ययलक्षणं एकस्मिन् पक्षे भवेदेव तर्हि प्रत्ययलक्षणत्वेन परतः सुप्रत्ययः लब्धः तर्हि सः सम्बुद्धिसंज्ञकः परतः लब्धः यदि तदेव कथयति प्राप्तं नुमं वारयितुं तर्हि यः प्राप्यमाणः नुं भवति वारि इत्यत्र तस्य वारणाय अजग्रहणम् अर्थवत् नाम अजग्रहणं प्रकृतसूत्रे यत् कृतं वर्तते तद् ग्रहणम् अर्थवत् भवति नाम अर्थवत्वं तस्य वर्तते अर्थवत् भवति अजग्रहणं नलुमताङ्गस्य इत्यस्य अनित्यत्वे लिङ्गम् इत्याहुः नाम प्रबला युक्तिः एषा दर्शिता अस्ति नाम अनेन क्रमेण अनेन सिद्धान्तेन प्रकृते अजग्रहणं नुमः अनित्यत्वे तत्र नैव नलुमताङ्गस्य अनित्यत्वे ज्ञापकं भवत्येव अतः सम्बुद्धौ परतः नुं न भवेत् तस्य निवारणाय अत्र अजग्रहणं कृतं वर्तते तच्च तदेव सेत्स्यति नाम तदेव उक्तं किल नाम यदा अनित्यत्वं यदा वयं स्वीकुर्मः तदा प्रत्ययलक्षणेन नाम तस्य प्रत्ययलक्षणपक्षे प्राप्तं नुमं वारयितुं नुं यः वर्तते तस्य निवारणाय अजग्रहणम् अत्र कर्तव्यं भवति इति सम्यक् यतः प्रकृते अनित्यत्वम् आश्रित्य एव प्रत्ययलक्षणसन्दर्भे नुं खलु प्राप्तः भवति अनित्यत्वमस्ति तर्हि एकत्र नलुमताङ्गस्य इति प्रवर्तेत अपरत्र न प्रवर्तेत यत्र न प्रवर्तेत तत्र प्रत्ययलक्षणद्वारा नुं भवेत् एवं खलु यदि प्रत्ययलक्षणं सर्वात्मना एव नास्ति यदि प्रत्ययलक्षणं सर्वात्मना अस्ति तर्हि तु नुमः प्रवृत्तिरेव नास्ति तर्हि तु अजग्रहणं व्यर्थं परन्तु एतेनैव ज्ञायते अजग्रहणं यत् कृतं वर्तते तत् प्रत्ययलक्षणम् अनित्यं वर्तते नाम क्वचित् इदं प्रत्ययलक्षणं न भवति अतः सम्बुद्धौ परतः नकारस्य तत्र लोपस्य प्रसक्तिः न स्यात् तस्मात् वारणाय प्रकृते तत्र अजग्रहणं कृतं वर्तते अजग्रहणे कृते सति तु परतः सुप्रत्ययः वर्तते अनित्यत्वे नाम नलुमताङ्गस्य इत्यस्य अनित्यत्वे पक्षे अपि परतः सुप्रत्ययः यः वर्तते तस्य सकारः सम्प्राप्तः भवति सः न अच् अतः कृत्वा नुम् अपि न भवति सूक्ष्मः अत्र विचारः अस्ति परन्तु समग्रया एकाग्रतया यदि पश्यन्ति तर्हि सर्वम् अस्ति अत्र ज्ञातुं च शक्यते क्लेशः एव नास्ति अस्तु इत्याहुः नाम इति केचन कथयन्ति विद्वांसः प्रतिपादयन्ति इति भावः कुत्र आहुः इति अग्रिमः विषयः प्रौढग्रन्थेषु महाभाष्यादिषु आहुः कथयन्ति अस्तु अग्रे अस्ति अत एव इकोचि इति सूत्रे तत्र इदानीं प्रामाण्यं यच्छन् अस्ति नाम इदं सर्वं विचिन्त्य एव अभियुक्तैः इदं ज्ञापकम् आविष्कृतं वर्तते तत्र महाभाष्यस्य प्रामाण्यम् अस्ति कथयति अतएव इकोचि विभक्तौ इति सूत्रे हेत्रपो इति एङ्ह्रस्वात् इति सूत्रे हेत्रपु इति च भाष्यं सङ्गच्छते इति द्विविधं रूपं कुतः लब्धम् अतः एव लब्धं यदा नलुमताङ्गस्य इति अनित्यतां भजते अन्यथा न प्राप्तुं शक्यते स्म एवं किल अतः भाष्यप्रयोगं पुरस्कृत्य एव तत्र पश्यन्तु कथं विद्वद्भिः
पाणिनीयस्य पाणिनेः सूत्रेष्वेव, आचार्यस्य पाणिनेः सूत्रेषु एव एते सिद्धान्ताः आविष्कृताः वर्तन्ते। किञ्च एते सिद्धान्ताः प्रबलाः एव सन्ति। वस्तुतः सूत्रकारस्य इदम् अभीष्टमेव अस्ति, परन्तु नलुमताङ्गस्य इत्यस्य तस्यापि अनित्यत्वम् अभीष्टमेव वर्तते। अतः एव सः अत्र अचि इत्यस्य ग्रहणं कृतवान्। यतोहि सः जानाति नपुंसकलिङ्गेषु इगन्तानां सम्बोधने विकल्पेन रूपद्वयं दृश्यमानं वर्तते। हे वारे, हे वारि, हे त्रपु, हे त्रपो। तच्च नलुमताङ्गस्य इत्यस्य नित्यत्वे सति न सम्भवति। एवं खलु। अतः अनित्यत्वं प्रतिपाद्यते इति कश्चन अतीव विशिष्टः विचारः अत्र कृतः वर्तते। मूले अपि तस्य च व्याख्यानम् अतीव सरलतया निर्दुष्टतया अस्माकं कृते व्याख्यात्रा कृत्वा प्रदत्तं वर्तते। समीचीनं। ततः तत्र अग्रे एतावता अस्माभिः वारि इति शब्दस्य तत्र तिस्रः विभक्तयः, वस्तुतः द्वे विभक्ति साधिते इत्येव वक्तव्यं। नाम प्रथमा सम्बोधनप्रथमा, द्वितीया विभक्तिः च। वारि वारिणि, वारीणि, वारि वारिणि, वारीणि, हे वारे, हे वारि, हे वारिणि, हे वारीणि इति एतावन्ति रूपाणि एतावता साधितानि सन्ति। ततः अग्रे इदानीं तृतीया विभक्तेः उपक्रमः वर्तते, तृतीया साधनीया। व्याख्याता मूलं प्रति इङ्गितं करोति, कथयति आङ्गोनेति। मूले पश्यन्तु, आङ्गोना, वारिणा, आङ्गोना स्त्रियाम् इति रूपम् अस्माभिः पूर्वं पठितं वर्तते। सम्यक्। अतः वारि टा, टा स्थाने न, वारि न, णत्वं भवति अट्कुवाङ्नुं व्यवायेपि इत्यनेन। वारिण इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र द्विवचनं प्रति अपि गच्छामः, परन्तु ततः पूर्वम् अत्र तृतीया विभक्तेः एकवचने एव कश्चन विशेषः अस्ति उच्यमानः। तत्र व्याख्यात्रा कथयति रूपे विशेषाभावे अपि नुमपेक्षया परत्वात् नाभावस्य एव न्याय्यत्वात् इति भावः इति। एवं किल। नाम नुमं यदि करोति, नाम नपुंसकलिङ्गस्थः अयं शब्दः वर्तते, तर्हि अजादिविभक्तिः अपि परतः वर्तते। अतः नुमम् अत्र कुर्मः। अतः वारि न आ, तदापि वारिणा इति रूपं सिद्ध्यत्येव खलु। तथापि अत्र नुमः नादेशस्य च इत्यनयोः उभयोः युगपत् तत्र उपस्थित्या अस्माभिः परतः विद्यमानं यत् शास्त्रं वर्तते तस्य एव कार्यस्य अत्र प्रवृत्तिः दर्शनीया। यतोहि आङ्गोना स्त्रियाम् इति हरिणा इत्यादिषु तत्र साधनाय अस्माभिः यद्रूपं साधितं, तत्र आङ्गोना स्त्रियाम् इति यत् प्रवृत्तं तस्य यानि निमित्तानि सन्ति तानि सर्वाणि अपि निमित्तानि अत्र अपि वर्तते। नाम नपुंसकलिङ्गे इकारान्तात् शब्दात् टायां परतः, अर्थात् टा विभक्तौ परतः सर्वाणि निमित्तानि लभ्यन्ते एव। अतः अत्र न्याय्यत्वात् अस्माभिः नादेशः एव आश्रयणीयः इति भावः। ततः द्विवचनं भवति। तत्र वारिभ्यां, भ्यामि परतः वारिभ्याम् इति रूपं भवति, बहुवचने वारिभिः इति रूपं भवति। तत्र नास्ति विशेषः। अग्रे
तत्र चतुर्थी विभक्तिः अस्ति। चतुर्थी विभक्तौ तत्र ङे प्रत्ययः परतः भवति, अतः तत्र वारि ए इति स्थितिः भवति। एवं किल? तत्र वस्तुतः इदानीं नपुंसकलिङ्गे आदौ नुम् कर्तव्यः अथवा गुणः कर्तव्यः। यद्यपि गुणस्य अपेक्षा अत्र नास्ति। कः गुणः? घेर्ङिति। क्व कृतः? हरये इति रूपसाधनाय अस्माभिः कृतः खलु। सः गुणः अत्र कर्तव्यः वा अथवा नुम् आदौ कर्तव्यः वा इति तत्र जिज्ञासा जायते। व्याख्याता कथयति पश्यन्तु। ङसि ङसोर्विशेषमाः इति। परन्तु व्याख्याता यदु वदन्नस्ति ङसि ङसोः विशेषं, वस्तुतः सः विशेषः केवलः ङसि ङसोः एव नास्ति। सः विशेषः ङे अर्थात् चतुर्थी विभक्तौ परतः अपि अस्ति। नाम ङे प्रत्यये परतः अपि एतं विशेषं भवन्तः अवगच्छन्तु, यः विशेषः इतः अग्रे ग्रन्थकारेण उच्यमानः वर्तते। एवं खलु। अतः कोऽसौ विशेषः इति चेत् तदेव कथयति। घेरिति मूले पश्यन्तु। घेर्ङिति इति गुणे प्राप्ते अर्थात् चतुर्थी विभक्तेः एकवचने आदौ तदेव ङित् प्रत्ययः परतः वर्तते, गुणः प्राप्तः। यदि गुणः स्यात् तस्य अवादेशः स्यात् तर्हि वारये इति अनिष्टं रूपं स्यात्, रूपमपेक्षितं वारिणे। एवमेव पञ्चम्याम् एकवचने, षष्ठ्याम् एकवचने चापि वारेः वारेः एवं रीत्या अनिष्टं रूपद्वयं स्यात्। अन्यत्रापि अनिष्टता स्यात् यत्र यत्र घी कार्यं वर्तते। सप्तम्यामपि अनिष्टं कार्यं स्यात्। अच्छघेः इत्यस्य प्रवृत्तौ वारौ इति किमपि स्यात्। एवं खलु। तदेव नाम इति गुणे प्राप्ते। गुणः कथं सम्प्राप्तः भवति? व्याख्याता कथयति। नुमं बाधित्वा परत्वात् गुणे प्राप्ते इत्यर्थः। नाम इकोचि विभक्तौ इति यत् सूत्रापेक्षया तत्र घेर्ङिति इति सूत्रम् अष्टाध्याय्यां परत्वं भजते। अतः उभयोः सूत्रयोः प्राप्तयोः सतोः प्रकृते गुणः स्यात्, यतः परशास्त्रस्य बलवत्वं भवति। किञ्च प्रकारान्तरेण प्रकृते नुमः बलवत्वम् अपि नास्ति। अर्थात् वयं परापेक्षयापि नित्यं, नित्यापेक्षयापि अन्तरङ्गम् अथवा परनित्यापेक्षयापि अन्तरङ्गम् अथवा परनित्यान्तरङ्गापेक्षयापि अपवादं मन्यामहे। परन्तु एषः नित्यत्वं वा नाम नुम् यः वर्तते सः नित्यत्वं वा अन्तरङ्गत्वं वा न भजते। परत्वं तु सुतरां नास्ति। तर्हि प्रकृते अस्य अपवादः एव अस्ति। कः? तत्र नाम अस्य बाधकः भवति तत्र घेर्ङिति इति परत्वात्। अत एव तत्र उक्तं नुमं बाधित्वा परत्वात् गुणे प्राप्ते। नुमः बाधं कृत्वा परत्वात् गुणः प्राप्तः भवति, परन्तु गुणः अत्र नापेक्षितः। अस्याः पङ्क्तेः एवम् अर्थः वर्तते इति कृत्वा व्याख्याता कथयति गुणे प्राप्ते इत्यर्थः। कस्य? घेर्ङिति इति गुणे प्राप्ते इत्येतावतः वाक्यस्य अथवा एतावत् वाक्यं यद् वर्तते तस्य। तर्हि गुणः वारणीयः खलु, सः तु नापेक्षितः, नुमेव अपेक्षितः। तर्हि किञ्चन तादृशं वचनं कर्तव्यं येन गुणः अत्र वारितः स्यात्। तदर्थम् अत्र वार्तिकम् एकम् उच्यमानं वर्तते। तद्वार्तिकम् अधुना अस्माभिः पठ्यते। व्याख्याता इङ्गितं करोति। वृद्ध्यौ त्वेति
वार्तिकम् एवम् अस्ति। वृद्ध्यौ त्वत्त्रिज्वद्भावगुण पुनः पठामि। वृद्ध्यौ त्वत्त्रिज्वद्भावगुणेभ्यो नुं पूर्वविप्रतिषेधेन इति। वार्तिकस्य पदच्छेदं पश्यामः। वृद्ध्यौ त्वत्त्रिज्वद्भावगुणेभ्यः इति एकं पदं वर्तते, पञ्चम्यन्तं वर्तते, पञ्चमी विभक्तेः बहुवचनान्तं वर्तते। नुं प्रथमान्तं भवति पूर्वविप्रतिषेधेन। पूर्वश्चासौ विप्रतिषेधः, पूर्वविप्रतिषेधः तेन पूर्वविप्रतिषेधेन एवं किल इति अत्र इदं वार्तिकं। कोऽर्थः वार्तिकस्य अर्थः सरलः। व्याख्याता तत्र कथयति वार्तिकं तावदेव। यतः वार्तिके अर्थः सरलः अस्ति, किं कथयति, वार्तिकस्य अर्थः कथम् अवगन्तव्यः नाम तत्र प्रथमं यत् पदं वर्तते तस्य विग्रहं यदा कुर्मः तदा वार्तिकस्य अर्थः इतोपि स्वयमेव स्फुटतां यास्यति। वृद्धिश्च औत्वञ्च त्रिज्वद्भावश्च गुणश्च। वृद्ध्यौ त्वत्त्रिज्वद्भावगुणेभ्यः गुणाः तेभ्यः वृद्ध्यौ त्वत्त्रिज्वद्भावगुणेभ्यः नुं पूर्वविप्रतिषेधेन भवति। नाम नुमः अपेक्षया एतानि सर्वाणि अपि कार्याणि परत्वं भजन्ते। अष्टाध्याय्यां वृद्धिः अस्ति काचित्, सापि नुमः परतः वर्तते। औत्वम् अस्ति किञ्चन, तदपि गुणः नुमः परत्वं भजते। त्रिज्वद्भावः वर्तते किञ्चन, त्रिज्वद्क्रोष्ठुः, तदपि गुणः परत्वं भजते। नैव नुमः परत्वं भजते। एवमेव गुणः वर्तते, सोऽपि तत्र नुमः परत्वं भजते। परन्तु एतेषां प्रवृत्तिः नुमं प्रबाध्य न स्यात्। अन्यत्र तु स्यात्। यत्र नुमः प्रसङ्गः नास्ति तत्र तु एते यथावकाशं यथाशास्त्रं प्रवर्तन्ते। परन्तु प्रकृते एते परतः सन्तः अपि नुमं प्रबाध्य नैव प्रवर्तेरन्। एतदर्थम् उक्तं पूर्वविप्रतिषेधेन एतानेव प्रबाध्य नुं प्रवर्तेत। पूर्वविप्रतिषेधः च अस्माभिः विप्रतिषेधे परं कार्यम् इत्यतः आरभ्य श्रूयमाणः वर्तते। प्रायः शास्त्रान्तं यावदपि श्रोष्यते मध्ये मध्ये। अयञ्च अर्थः भाष्यकारसम्मतः। तैः भाष्यकारेण तत्र परशब्दः अभीष्टार्थवाचकः इत्युक्तं वर्तते। अतः लक्ष्यानुरोधेन परशब्दात् परार्थोऽपि स्वीक्रियते, पूर्वार्थोऽपि स्वीक्रियते। समीचीनम्। तर्हि किं भविष्यति? वारिणे वारिणः वारिणोः इत्यादीनि रूपाणि अस्माभिः साधयिष्यते। भवन्तः अवगतवन्तः एव सन्ति यत् घेर्ङ् इति यः गुणः वर्तते तस्य गुणस्य चर्चा अस्मिन् वार्तिके कृता वर्तते। अतः अयं गुणः परतः परः सन्नपि अत्र न प्रवर्तते, अपि तु नुमेव अत्र प्रवर्तते। तर्हि वारिन् ए इत्यस्यां स्थितौ अग्रिमाणि कार्याणि कृत्वा रूपाणि अस्माभिः साधनीयानि। परन्तु रूपाणां साधनात् पूर्वं तत्र केचन विचाराः अथवा वृद्ध्यादयः ये परिगणिताः अत्र वाक्ये तेषां वृद्ध्यादीनाम् उदाहरणानि व्याख्याता कथयन्नस्ति, येन वार्तिकस्य स्पष्टता अत्र एव अधिदृढां स्यात्। ततः आगते अग्रे समये व्याख्यातारः झटिति एतद् वार्तिकं संस्मृत्य स्पष्टतां प्राप्नुयुः। अतः यानि उदाहरणानि तत्र कथयन्नस्ति अथवा यां चर्चाम् अग्रे कथयन्नस्ति तां चर्चां पश्यामः। उदाहरणानि वा अथवा किमपि अन्यत् कथयन्नस्ति वा इति पश्यामः किं कथयति इति। कथयति वृद्ध्यादीनां क्रमेण गावौ हरौ क्रोष्टा हरये इत्यवकाशः। नाम वृद्धिः, अस्मिन् वार्तिके वृद्धिः परिगणिता खलु।
तस्याः गावौ इत्यत्र अवकाशः वर्तते, अचुण्यणिति इति, एवं खलु। औत्वस्य अवकाशः हरौ इत्यत्र वर्तते। किञ्च त्रिज्वद्भावस्य अवकाशः क्रोष्ट्रा इत्यत्र वर्तते। गुणः इत्यस्य अवकाशः हरये इत्यत्र वर्तते, एवं खलु। गावौ इत्यत्र अचुण्यणिति, हरौ इत्यत्र अच्चघेः औत्वं भवति। त्रिजुतक्रोष्टो इत्यनेन त्रिजुतभावः भवति, तस्य अवकाशः क्रोष्ट्रा इत्यत्र वर्तते। गुणः इत्यस्य अवकाशः हरये इत्यत्र वर्तते। समीचीनं। कथयति नुमः अवकाशः वारिणी इति। नुमः अवकाशः तु वारिणी इत्यादिषु वर्तते। तत्रापि आगत्य अथवा एतत् सदृश नपुंसकलिङ्गरूपेषु वर्तते। अतः लिङ्गं प्रति आगत्यापि नुमं प्रबाध्य तस्य समापनमेव कर्तुम् इच्छन्ति यदि एते के वृद्ध्यौ त्रिजुतभावगुणाः, तर्हि नुमः किं प्रयोजनम्? अतः वार्तिककृता उक्तं नैव भोः, युष्माकं सर्वेषां स्वकीये स्वकीये क्षेत्रे कार्यमस्ति, एतं नुमम् आगत्य अत्र न पीडयन्तु, गच्छन्तु इतः। अतः अत्र तु नुमः एव इदं क्षेत्रं वर्तते, नुम् एव अत्र प्रबलः वर्तते। विप्रतिषेधं पुरस्कृत्य भवताम् अत्र अधिकारः नास्ति। नाम तत्र वारिणीति तत्र उदाहरणाय उक्तं, यद्यपि चतुर्थ्यामपि अयमेव प्रसङ्गः, पञ्चम्यां षष्ठ्यां च सप्तम्यां च सर्वत्र अयं प्रसङ्गः अस्ति। सर्वत्र तत्र नुमं नाम वृद्ध्यौत्वादीन् प्रबाध्य नुमः एव प्राबल्यम् अस्माभिः कर्तव्यं, यत्र यत्र यथा यथं वृद्ध्यौत्वादिकं यद्यच्च प्राप्यमाणं वर्तते। समीचीनम्। अग्रे कथयति अतिसखीनि इति जश्रसोः सख्युरसम्बुद्धौ इति णित्वात् वृद्धिः परत्वात्, नाम णित्वात् वृद्धिः परत्वात् नुमं बाधित्वा प्राप्ता। इदानीम् उदाहरणानि कथयन् अस्ति, एवं खलु। अतिक्रान्तं सखायं यत्कुलं तत्कुलम् अतिसखिकुलम् इति नपुंसकलिङ्गे कश्चन शब्दः अतिसखीति भवति, इकारान्तः। तत्र कथयन् अस्ति, कथयति जश्रसोः सख्युरसम्बुद्धौ इति णित्वात्, सख्युरसम्बुद्धौ इत्यनेन जश्रसोः णित्वं खलु विधीयते। सखायो इत्यत्र खलु अस्माभिः पठितं, भवन्तः स्मरेयुः। सखायौ सखायः इत्यादीनि खलु पठितानि, तत्स्मरेयुः। कथयति णित्वात् वृद्धिः परत्वात्, नाम णित्वात् वृद्धिः या अस्ति, केन सा वृद्धिः तत्र प्राप्ता भवति? तत्र अचुण्यणिति इत्येव किल। यतः णित्वे सति तेनैव तत्र वृद्धिः कर्तुं क्रियते। कथयति परत्वात् नुमं बाधित्वा प्राप्ता। अचुण्यणिति वृद्धिः परतः वर्तते, अतः नुमं प्रबाध्य प्राप्ता, परन्तु नापेक्षिता, अन्यथा नुं न स्यात्, अतिसखीनि इति च रूपं न स्यात् इति। वृद्धेः नुमा पूर्वविप्रतिषेधेन इदम् उदाहरणम्। अधुना औत्वस्य नुमा पूर्वविप्रतिषेधेन उदाहरणम् अग्रे उच्यते। कथयति वारिणि इत्यत्र, नाम सप्तमीविभक्तेः एकवचनमस्ति, इदम् अचिरेण अस्माभिः साधयिष्यते। अत्र कथयति नौ तु, नाम ङिप्रत्यये परतः तु अच्चगेः इति औत्वं प्राप्तं, यतः अच्चगेः अपि तत्र अष्टाध्याय्यां नुमः परत्वं भजते, एवं किल। अच्चगेः इति औत्वं प्राप्तम्। अग्रे कथयति प्रियक्रोष्टूनि, खलु। प्रियः क्रोष्टा यस्य अथवा येषां कुलानां, तानि कुलानि
क्रोष्टूनि एवं रीत्या बहुव्रीहिं पुरस्कृत्य किमपि नपुंसकलिङ्गे अत्र प्रयोगः साधितः। कथयति प्रियक्रोष्टूनि इत्यत्र जश्शसोः त्रिज्वत्वं प्राप्तं। केन? त्रिज्वतक्रोष्टुः, तदपि नुमः परत्वं भजते, एवं खलु। परन्तु त्रिज्वत् भावः न भवति, नुमेव विप्रतिषेधेन भवति। अतः प्रियक्रोष्टूनि इत्येव रूपं भवति, एवं खलु। अग्रे कथयति वारिशब्दात् ज्ञादौ गुणः प्राप्तः। वारिशब्दः यः वर्तते तस्मात् ङयादौ, ङयादौ, ज्ञादौ इति न, ङयादौ, ङे आदौ येषां ते ङयादयः, नाम ङे प्रत्यये परतः, ङसि अपि ङस् अपि गुणः प्राप्तः, नाम गुणः सम्प्राप्तः भवति। कथयति अत्र पूर्वविप्रतिषेधान् नुमेव इत्यर्थः। अधुना सोदाहरणं समग्रस्य वार्तिकस्य अर्थं कथितवान् व्याख्याता। अतः प्रकृते नुमेव भवति, नान्यत् किमपि। एवं किल इति तत्र वार्तिकस्य प्रयोजनं भवति। अधुना वयं यथाक्रमम् अग्रिमाणि रूपाणि साधयामः। चतुर्थी विभक्तिः अस्ति, एकवचनं सत्यम् एकवचनम् अस्ति, इदविभक्तिः परतः भवति, नुमेव भवति, गुणः न भवति इति जानीमः। यतः विप्रतिषेधपरकं वचनम् अस्माभिः लब्धम्, अतः नुमेव इदानीं सर्वत्रापि यत्र नपुंसकलिङ्गे प्राबल्यं भजते। तदेव च कथयन्नस्ति ङै, अर्थात् ङे प्रत्यये परतः गुणं बाधित्वा नुमिणत्वे रूपं। नुं भवति वारिन् ए इत्यवस्थायाम् अणत्वे च सति वारिणे इति रूपं सिद्धं भवति। समीचीनं। ततः चतुर्थी द्विवचने तत्र भ्यामि सति वारिभ्याम् इति पूर्ववदेव रूपं भवति। भ्यसि सति वारिभ्यः इति रूपं भवति। पञ्चमी विभक्तेः एकवचने, षष्ठी विभक्तेः च एकवचने किं भवति इति व्याख्याता कथयति, इङ्गितं करोति। वारिणः इति मूले पश्यन्तु, वारिणः इति रूपं दत्तं खलु। कथयति ङसि ङसोः गुणं बाधित्वा नुमिणत्वे रूपम्। अत्रापि घेर् इति प्राप्नोति एव हरेः इतिवत्, परन्तु नुमेव भवति, ततः णत्वं भवति। हरिन् क्षन्तव्यः, वारिन् अस्, वारिनस्, णत्वं वारिणस्, सस्य रुत्वे विसर्गे सति वारिणः इति रूपं तत्र भवति। समीचीनं। द्विवचने वारिभ्यां, बहुवचने वारिभ्यः इति पञ्चमी विभक्तिः। षष्ठी विभक्तेः एकवचने वारिणः यथा पञ्चमी विभक्तेः एकवचने साधितः तद्वत् अत्रापि भवति, नास्ति व्यत्यासः। षष्ठी द्विवचनस्य रूपं कथयति वारिणोः। कथयति ओसि यणं बाधित्वा नुमिणत्वे रूपम् इति। ओसि तु क्लेशो नास्ति, ओसि परतः तत्र इको यणचि इति पूर्वशास्त्रं प्राप्तं, तस्य परत्वात् नुमाबाधः क्रियते, अतः अत्र वार्तिकस्य अपेक्षा नास्ति, एवं किल। अतः नुमि सति तत्र नकारव्यवधानेन अचपरकत्वाभावात् इको यणचि इति न प्रवर्तते। समीचीनम्। अतः वारिन् ओस्, वारिनोस्, णत्वं रुद्रविसर्गत्वं च वारिणोः इति रूपं तत्र सिद्धं भवति। बहुवचनविषये अधुना चर्चा क्रियते। कथयति वारि आमि इत्यत्र परत्वात् नुटं बाधित्वा नुमि प्राप्ते आहा, एवं खलु। इदानीं ह्रस्वनद्यापो नुट् इति पूर्वशास्त्रम् अस्ति, इकोचि विभक्तौ इति परशास्त्रं वर्तते। अतः प्रकृते परत्वात्, नाम वारि आम् इत्यवस्थायां वारि इत्यस्य नुमागमः स्यात् वा आमः इत्यस्य नुडागमः स्यात् वा इति चेत् नुं विधायकं सूत्रं तत्र
परत्वं भजते, अतः नुम् स्यात्। एवं खलु। अतः नुमि सति तत्र वारिन् आम्, वारिणाम् णत्वे सति वारिणाम् इति रूपं स्यात्। रूपं किमपेक्षितं? वारीणाम् इत्यत्र जागरूकतया सूक्ष्मां बुद्धिं कुर्वन्तु। नुमि सति वारिणाम् इति स्यात्, दीर्घः न स्यात्, अग्रे कथयिष्यते। वारिणाम् इति स्यात्, दीर्घः न स्यात्। तद्विषये अचिरेण व्याख्याता कथयन्नस्ति अग्रे। नुटि सति तु वारीणाम् इति सिद्ध्यति, परन्तु समस्या एषा, नुटं प्रबाध्य नुम् अत्र जायमानं वर्तते परत्वात्। अतः कथयति नुमि प्राप्ते आह, कथयति किं? नुमचिरत्रिजोद्भावेभ्यो नुट्पूर्वविप्रतिषेधेन इति वार्तिकम् अस्माभिः पूर्वं पठितम्। मूले तत्र इङ्गितं कृतं, नुमचिरत्रिजोद्भावेन नुट्पूर्वविप्रतिषेधेन। सम्यक्। तर्हि वृद्ध्यौत्वत्रिजोद्भावगुणेभ्यः नुट्पूर्वविप्रतिषेधेन इति यत् पठितं तादृशमेव, परन्तु अर्थः भिन्नः। इदं वार्तिकं भवति किं? नुमचिरत्रिजोद्भावेन नुट्पूर्वविप्रतिषेधः, नुमचिरत्रिजोद्भावेभ्यः नुट्पूर्वविप्रतिषेधेन इति उच्यते खलु। नुमचिरत्रिजोद्भावेन इति न, इति मया अशुद्धं वार्तिकम् उच्यमानमस्ति। अवधानेन वार्तिकस्य यथार्थस्वरूपं मनसि स्थापयामः। नुमचिरत्रिजोद्भावेभ्यो नुट्पूर्वविप्रतिषेधेन। अतः प्रकृते नुमं बाधित्वा नुडेव भवति। एवं किल? नुम् अङ्गस्य भवति, नाम वारि इति शब्दस्य भवति, नुट् तु आमः भवति इति भावः। सम्यक्। तर्हि का स्थितिः जायते? वारीनाम्, इदानीं नामी इत्यस्य प्रवृत्तिः भवति, वारीनां, तदनन्तरं णत्वं भवति, वारिणाम् इति सूत्रं इति रूपं सिद्धं भवति। अत्र व्याख्याता अग्रे कथयति, नुम्नुटोः को विशेषः इत्यतः आह, नाम कथञ्चित् नुटा सत्यपि नकारः लभ्यते एव, नुमा सत्यपि मध्ये नकारः लभ्यते एव, तर्हि अनयोः विशेषः कः? किमर्थं नुमं प्रबाध्य नुडेव प्रवर्तते, तदर्थमपि वार्तिकं कृतं वर्तते इति चेत् इत्यतः आह कथयति किं? नामी इति दीर्घः, मूले उक्तं खलु, नामी इति दीर्घः। एवं खलु कथयति, नुमि तु सति, यदि नुम् अत्र क्रियेत तर्हि तु तस्य अङ्गभक्तत्वात्, नाम अङ्गस्य भक्तत्वम् अथवा अङ्गस्य भक्तः स्यात् सः। कः? नुम्। भक्तः नाम अवयवः। अङ्गं किं? वारि। तर्हि नकारान्तम् अङ्गं सम्पन्नम् अधुना कथयति, नामी इति दीर्घो न स्यात्, परतः नाम नास्ति अधुना, परतः तु आम् अस्ति। एवं किल? पुनश्च अङ्गस्य अन्ते केनचन स्वरेण भाव्यं खलु, तस्य स्थाने यदि दीर्घेण भाव्यं, परन्तु तत्र तु नकारः अस्ति। वा न वा? तर्हि नामी इत्यनेन दीर्घ एव न स्यात् भोः। तस्मात् प्रकृते अनिष्टं रूपं वारिणाम् इति ह्रस्व इकारयुक्तं लभ्येत। अतः नुडेव अत्र कर्तव्यः इति भावः। तेन वारीणाम् इति रूपं यथा अस्माभिः साधितं तत् भवति सिद्धम्। समीचीनम्। अग्रे कथयति, वारिणि नाम सप्तमी विभक्तेः एकवचनस्य रूपं कथयन्नस्ति। कथयति, नौ अच्चघेः इति औत्वं परमपि बाधित्वा वृद्ध्यौत्व, अर्थात् वृद्ध्यौत्व त्रिजोद्भावगुणेभ्यो नुट्पूर्वविप्रतिषेधेन इति पूर्वविप्रतिषेधान् नुम्, नाम पूर्वविप्रतिषेधं पुरस्कृत्य प्रकृते नुमेव भवति इति। समीचीनम्। अतः तत्र वारि न इ वारिणि णत्वं भवति, वारिणि इति सप्तमी विभक्तेः एकवचने इदं रूपं सिद्धं भवति।
समीचीनम्। अग्रे कथयति मूले हलादौ हरिवत्, परन्तु तत्र द्विवचने किं रूपं नाम हलादौ तु अस्माभिः साधितानि एव, परन्तु सप्तमे द्विवचने पूर्ववदेव नाम षष्ठी द्विवचनवदेव वारिणोः इति रूपं, बहुवचने वारिषु, बहुवचने नुमः अवकाशः नास्ति, यतः अज्विभक्तिः परतः नास्ति, अजादिविभक्तिः परतः नास्ति, अतः वारिषु इत्येव तत्र रूपं भवति। एवञ्च इकारान्तनपुंसकलिङ्गशब्देषु तत्र वारि इति प्रथमः शब्दः यः ग्रन्थकारेण स्वीकृतः तत्शब्दगतः विशेषः अत्र सम्पन्नः भवति। परन्तु इकारान्तनपुंसकलिङ्गशब्देष्वेव अस्माभिः इतोपि अग्रे विचाराः सन्ति पठनीयाः। अतः अग्रिमः विचारः नाम अग्रे सूत्रं तृतीयादिषु भाषितपुंसकम् इत्यादि सूत्रं यद् अग्रे ग्रन्थकारेण उपस्थाप्यमानं वर्तते, तस्य सूत्रस्य अथवा तस्मिन् सूत्रे प्रवेशार्थं या अवतरणिका अपेक्षिता अस्ति तदर्थं व्याख्याता अधुना अग्रे वक्तुम् आरब्धवान् अस्ति। किं कथयति पश्यन्तु। न विद्यते आदिः, आदिर्नाम उत्पत्तिः, यस्य सः अनादिः ईश्वरः। समीचीनम्। बहुव्रीहिः अस्ति, उत्तरपदार्थप्राधान्यं भवति इति जानीमः। अग्रे कथयति अनादिः अविद्या, एवं किल। न विद्यते आदिः यस्याः सा अविद्या अथवा विद्या, यथा अविद्यायाः विद्यायाः च अपि सामान्यमर्थं वयं जानीमः। गूढार्थः उपनिषत्सु भवति। विद्यया मृत्युं तीर्त्वा अमृतम् अश्नुते, अविद्यया मृत्युं तीर्त्वा अमृतम् अश्नुते इति उभयथापि श्रूयते खलु। परन्तु तत्र अविद्या का विद्या का इति औपनिषदः विषयः। परन्तु वयं वक्तुं शक्नुमः विद्या अस्ति यदि तर्हि अविद्या अपि अस्ति एव। विद्या कुतः आरम्भः तस्याः जातः, कश्चन आरम्भः वर्तते वा तस्याः, न जानीमः, अनादिः सा। तदा अविद्या अपि नासीत् इति वक्तुं न शक्यते, अविद्या अपि आसीत्। अतः कृत्वा इदम् उदाहरणमत्र व्याख्यात्रा स्वीकृतं स्यात् इति चिन्तयामि। अथवा मया असङ्गतं व्याख्यातं वा। न विद्यते आदिः यस्याः, सत्यं मया सम्यगेव उक्तं। यतः नाम उत्तरपदार्थत्वेन अत्र व्याख्यात्रा अविद्या इति स्वीक्रियमाणं वर्तते। क्षन्तव्यः, अन्यपदार्थत्वेन अविद्या इति स्वीक्रियमाणं वर्तते पदं। यतः गते उदाहरणे ईश्वरः इति स्वीकृतं, तद्वत् प्रकृते अविद्या इति स्वीकृतं। नपुंसकलिङ्गे व्यवहरति अनादिब्रह्म न विद्यते आदिः यस्य ब्रह्मणः तद्ब्रह्म अनादिब्रह्म भवति। कथयति किमर्थमिदं सर्वम् उक्तवान् अस्ति। क्रमशः अस्माभिः काचित् यात्रा अधुना अग्रे कर्तव्या वर्तते। कश्चन विशिष्टश्च सिद्धान्तः ज्ञातव्यः वर्तते, विशिष्टः पारिभाषिकः शब्दः अपि ज्ञातव्यः वर्तते, यस्य अष्टाध्याय्याम् अग्रे तत्तत्प्रकरणे अपेक्षा भविष्यति। अतः अवधानेन अग्रिमः विषयः श्रोतव्यः अधुना। कथयति त्रिलिङ्गोऽयं विशेष्य निघ्नः, नाम अनादिशब्दः यः वर्तते अयं बहुव्रीहिसमासकारणात्, नाम तस्मिन् आदिशब्दः श्रूयते खलु। यद्यपि आदिशब्दः पुल्लिङ्गे, परन्तु बहुव्रीहिसमासः यः वर्तते, बहुव्रीहिसमासनिष्पन्नः यः शब्दः अथवा निष्पन्नं यत् पदं भवति तत्पदं प्रायशः विशेषणभूतं भवति। तर्हि विशेष्यं तस्य विशेष्याणि यदि त्रिषु लिङ्गेषु वर्तन्ते तर्हि तद् बहुव्रीहौ निष्पन्नं पदम् अपि स्वाभाव्येन त्रिषु लिङ्गेषु भविष्यत्येव खलु। यतोहि यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य इति वयं जानीमः। अतः अनादिः ईश्वरः अपि भवति, अनादिः अविद्या वा विद्या वा अपि भवति,
अनादिः ब्रह्म अपि भवति। ब्रह्म, ब्रह्मणि, ब्रह्माणि नपुंसकलिङ्गे शब्दः वर्तते। त्रिलिङ्गोऽयं, नाम अनादिशब्दः त्रिलिङ्गोऽपि वर्तते। विशेष्य निघ्नः इत्युच्यते। एवं किल, नाम विशेष्यानुसारी भवति इति। तत्र विशेष्याधीनः, निघ्नः अर्थात् अधीनः। विशेष्यस्य अधीने यः, अथवा विशेष्यं निघ्नं यस्य, तत् सः विशेष्यनिघ्नः शब्दः भवति। अतः इतः अग्रे विशेष्यनिघ्नशब्दः यदापि ग्रन्थे आगच्छेत् तदा भवन्तः अवगच्छन्ति आम्, नाम विशेष्यानुसारम् अस्य विभक्तिलिङ्गवचनानि भवन्ति विशेषणपदस्य इति भावः। अग्रे कथयति, तस्य नपुंसकत्वे प्रथमाद्वितीययोः वारिवद्रूपाणि इति। नाम नपुंसकलिङ्गे वारिशब्दस्य यथा रूपाणि अस्माभिः साधितानि तद्वद् अनादिशब्दस्यापि भवन्ति। कथम्? अनादिब्रह्म, अनादिनी ब्रह्मणि, अनादीनि ब्रह्माणि, अर्थात् अनादि, अनादिनी, अनादीनि संबोधने हे अनादे, हे अनादि, हे अनादि, हे अनादिनी, हे अनादीनि, एवं संबोधने द्वितीयायां हे क्षन्तव्य अनादि, अनादिनी, अनादीनि, एवं रीत्या तत्र द्वितीयायां विभक्तौ रूपाणि ज्ञेयानि, प्रथमायां चापि। संबोधने यः भेदः वर्तते सः, यः अस्माभिः वारिशब्दः इत्यत्र पठितः, सः अत्रापि सर्वत्र नपुंसकलिङ्गप्रसङ्गे। समीचीनं। कथयति, टादिषु अचिविशेषणाः इति। नाम अचिपरतः प्रकृते टादिषु अस्ति, नाम टादिप्रत्ययेषु अस्ति कश्चन विशेषः, तं विशेषं कथयति। तदर्थम् अग्रे सूत्रम् अस्ति। सप्तमाध्यायस्य प्रथमपादस्य चतुस्सप्ततितमं सूत्रम्, अर्थात् अङ्गाधिकारस्थं सूत्रम् अग्रे वर्तते। किम्? तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य इति। सूत्रस्य पदच्छेदः ज्ञेयः। तृतीयादिषु सप्तम्यन्तं पदं भवति। भाषितपुंस्कम् इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। पुंवद्गालवस्य नैव, तृतीयं पदं भवति पुंवत् इति अव्ययपदं भवति। गालवस्य, गालवस्य इति षष्ठ्यन्तं पदं भवति। समीचीनं। विग्रहं पश्यामः। तृतीया आदौ यासां ताः तृतीयादयः, तासु तृतीयादिषु बहुव्रीहिसमासः अत्र भवति। सम्यक्। भाषितपुंस्कम् इत्यस्य पदस्य पदच्छेदः द्रष्टव्यः। भाषितः पुमान् येन, तत् भाषितपुंस्कं। भाषितपुंस् इति शब्दात् अत्र बहुव्रीहिसमासः वर्तते इति कृत्वा समासान्तः कप् प्रत्ययः भवति। भाषितः पुमान् यत् तद्भाषितपुंस्कं वर्तते इति तु विग्रहः अस्माभिः दृष्टः, विशेषार्थः अस्य अस्माभिः अग्रे द्रक्ष्यते, श्रोष्यते, तद्विषये चर्चा करिष्यते। अयञ्च विषयः अत्र मुख्यतया अवगन्तव्यः वर्तते। अन्यानि कार्याणि तु ज्ञातानि एव वर्तन्ते अनादिशब्दविषये, परन्तु अयं मुख्यतमः विषयः इदानीम् अनादिशब्दविषये उच्यमानः वर्तते। अग्रे च अस्य बहुत्र प्रयोजनं भविष्यति। समीचीनम्। इमानि अत्र भवन्ति पदानि। प्रकृते किं किम् अनुवर्तते इत्येतस्मिन् विषये अपि अग्रे कथयिष्यते, परन्तु ततः पूर्वम् इदानीं प्राधान्येन अत्र विमर्शः क्रियमाणः वर्तते यत् को नाम किं नाम भाषितपुंस्कम् इति। तद्विषये विज्ञाय ततः परं वयम् अत्र सूत्रार्थे अवतरिष्यामः, सूत्रार्थं ज्ञास्यामः, सूत्रार्थं विज्ञाय लक्ष्येषु तस्य
प्रवृत्तिं करिष्यामः। अद्यतनपाठे तावत् एतावानेव विशेषः भवतु। वयं तत्र अग्रिमे पाठे एतत् सूत्रविचारम् आदाय पुनः उपस्थिताः भविष्यामः। अत्रैव अद्यतनपाठः उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च अजन्तनपुंसकलिङ्गप्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।